ॐ श्रौत्रार्हन्ति जनेर्मुन्नेर्महर्षिभिरहर्दिवन्तोऽष्टुयमानोऽप्यगुणोऽभिर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः गुरुभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य उणादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य प्रथमस्य पादस्य अन्तिमः 12 पाठः अस्माकं क्रमे तत्र प्रवृत्तः। अत्र सर्वादौ वयं सूत्रं पठितवन्तः सप्यशूभ्यां तुट् च इति। सप अपि च अश इति आभ्यां धातुभ्यां कनिन् इति प्रत्ययः भवति, तस्य तुडागमश्च भवति। सप्त अष्ट इति रूपद्वयम् अत्र साधितं। ततः नै जहातेः इति अग्रिमं सूत्रं पठितं। तत्र नै उपपदे हा धातोः कनिन् इति प्रत्ययः भवति। अहन् इति तत्र रूपम् अस्माभिः साधितम्। अहः इति तस्य निष्पन्नं पदं भवति। तत्तु शब्दाधिकारप्रकरणे विस्तरेण अस्माभिः दृष्टं। ततः कनिन् प्रत्ययान्ताः केचन शब्दाः अन्तिमसूत्रेण निपातिताः। श्वन्नुक्षन् पूषन् प्लीहन् क्लेदन् स्नेहन् मूर्धन् मज्जन् अर्यमन् विश्वप्सन् परिज्मन् मातरिश्वन् मघवन् एते शब्दाः निपातिताः। येषु शब्देषु किं किं निपातितमिति अस्माभिः मूल्ये तत्र पठितम्। एते 13 कनिन् प्रत्ययाः निपात्यन्ते इति आदौ उक्तं। श्वयतीति श्वा, उक्षा, पूषा, प्लिहगतौ इति इकारस्य दीर्घत्वञ्च, प्लेहति इति प्लीहा अर्थात् कुक्षी व्याधिः। तथा क्लिदु आर्द्रीभावे क्लिद्यति क्लेदाचन्द्रः, स्निह्यतेर्गुणः स्निह्यति स्नेहः सुहृच्चन्द्रः। ततः मुह्यन्ति अस्मिन् आहते इति मूर्धा मुहेः उपधायाः दीर्घः धः अन्तादेशः रमागमश्च अत्र भवति इत्युक्तम्। मज्जति अस्थिषु मज्जा अस्थिसारः, अर्यपूर्वो मां क्व अर्यमा इत्यत्र इत्यर्थः। ततः विश्वंसात् इति विश्वप्सा इति प्रयोगः साधितः अग्न्यर्थे। परिजायते परिज्मा चन्द्रः, जनेरोपधालोपः मश्चान्तादेशः भवति अत्र परिज्मा इत्यत्र। ततः मातरि अन्तरिक्षे श्वयतीति मातरिश्वा इति अत्र धातोः इकारलोपः भवति। ततः महपूजायाम् इत्यस्य हस्य घः उगागमे च सति मघवा मघवन् इति शब्दे तत्र निष्पन्नं रूपं मघवा इति भवति इति पठितम्। गतपाठस्य अन्ते व्याख्यायाः इं पङ्क्तयः इत्थमासन्। मज्जेति मज्जन् शब्दस्य नकारान्तत्वेऽपि स्त्रीत्वविवक्षायां टाप् अप्युभ्यपेयते। सारो मज्जा नरित्वक्स्त्री इत्यमरः। अर्यमेति अर्यमा तु पुमान् सूर्ये पितृदेवान्तरेऽपि च इति मेदिनी। सूरसूर्यार्यमादित्य द्वादशात्मदिवाकराः इत्यमरः। परिज्मेत्यत्र प्रक्रियामाः जनेरोपधालोप इत्यादि मातरिश्वेति सप्तम्याः अलुक् निपातनात्। श्वसनः स्पर्शनो वायुर्मातरिश्वा सदा गतिः इत्यमरः। मघवन् शब्दे प्रक्रियामाः हस्य घ इति। इन्द्रो मरुत्वान् मघवा विडौजाः पाकशासनः इत्यमरः इति उणादिषु प्रथमः पादः इति एतावत्पर्यन्तः च व्याख्याभागः गते पाठे प्रवृत्तः। अयम् उणादिप्रकरणस्य प्रथमस्य पादस्य अन्तिमः पाठः 12 पाठः प्रवृत्तः। इदं प्रकरणञ्च अस्मत्क्रमे सम्पन्नतां गतम्। ततः
इदानीम् अस्माभिः अग्रिमस्य पाठस्य आरम्भः क्रियते। अधुना तावत् उणादिप्रकरणस्य द्वितीयपादस्य तत्र प्रथमः पाठः अस्माकं क्रमे आरब्धः भवति। तत्र प्रथमं सूत्रं पठामः। तत्र प्रकरणस्य आरम्भं कर्तुं तत्र मूले उक्तवान् अस्ति, अथ उणादिषु द्वितीयः पादः। व्याख्याता च कथयति अथ द्वितीयः पादः इति। सूत्रं प्रथमं मूले व्याख्यायां च दृश्यते, कृहृभ्यामेणुः इति। तत्र कृहृभ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं भवति। कृहृ इत्यनयोः इतरेतरयोगद्वन्द्वः अत्र भवति। ततः द्वितीयः पदः भवति एणुः इति। व्याख्याता कथयति, डुक्रियकरणे हरिहरणे आभ्याम् एणु प्रत्ययः, तस्मिन् परे धातोर्गुणः इति भावः। करेणुः हरेणुः इति। व्याख्याता कथयति, करेणुरिभ्यां स्त्रीनेभे इत्यमरः, करेणुर्गजयोषायां स्त्रियां पुंसि मतङ्गजे इति मेदिनी। एवं गजादिषु अर्थेषु अयं शब्दः दृश्यते कोशेषु। हरेणुः मूले उक्तं खलु, हरेणुः गन्धद्रव्यम्। व्याख्याता कथयति, हरेणुः खण्डिके चास्मिन्नित्यमरः, हरेणुर्ना सतीने स्त्री रेणुकाकुलयोषितोः इति मेदिनी। मेदिन्यामपि हरेणुशब्दस्य शब्दान्तराणि यानि उक्तानि, पर्यायशब्दाः ये उक्ताः, ते अत्र व्याख्यात्रा कथिताः इति। रूपद्वयम् एतेन सूत्रेण सिद्ध्यति। एतावानेव विशेषः च अत्र वर्तते। ततः अग्रे अग्रिमं सूत्रमधुना पश्यामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति, हनिकुशिनी इति उक्त्वा। मूले तु सूत्रं पश्यामश्चेत् हनिकुशिनीरमिकाशिभ्यः क्थन् इति भवति। अत्र हनिकुशिनीरमिकाशिभ्यः इति पञ्चमी बहुवचनान्तं भवति। क्थन् इति विधीयमानं प्रथमान्तं भवति। केषां धातूनाम् अत्र द्वन्द्वः, इतरेतरयोगद्वन्द्वः वर्तते, तद् व्याख्याता कथयन्नस्ति। हनहिंसागत्योः कुशनिष्कर्षे णीयप्रापणे रमुक्रीडायां काश्रिदीप्तौ येषां द्वन्द्वात् पञ्च सन्ति एते। तदेव कथयति अग्रे, एभ्यः धन् प्रत्ययः स्यात् इति। प्रथमः धातुः हन् इति भवति। तस्मात् क्थन् इति प्रत्ययः भवति, तस्य थ इति अवशिष्यते। व्याख्याता कथयति, अनुदात्तोपदेशो अनतितनोत्यादिनामनुनासिकलोपो झलिकिङ् इति अनुनासिकलोपः, नकारस्य लोपः एव भवति। यतः परतः क्थनि परतः अपेक्षितानि सर्वाणि निमित्तानि अस्मै सूत्राय लभ्यन्ते, अस्य सूत्रस्य वा लभ्यन्ते। अतः हथः इति सिद्ध्यति। मूले अर्थः उक्तः विषण्णः इति भावः, खिन्नमनस्कः, खिन्नो इति अर्थः भवति। कुशि निष्कर्षे इति धातुः अग्रिमः उक्तः, तत्सम्बद्धं रूपं तु कुष्ठः इति भवति। तर्हि कुष्ठ क्थनः थ अवशिष्यते। ष्टुनाष्टुः इति ष्टुत्वेन थकारस्य ठकारः भवति, कुष्ठः इति। व्याख्याता कथयति, व्याधिः कुष्ठं पारिभाव्यम् इति अमरः। सम्यक्। ततः अग्रे कथयति,
कोठो मण्डलकं कुष्ठश्वित्रे दुर्नामगार्षसि इत्यमरः। एवं रीत्या अमरे इतोपि अस्ति कुष्ठं मुण्डं शिधुबुस्तम् इत्यमरः। कुष्ठं रोगे पुष्करे स्त्री इति मेदिनी कोशश्च। ततः कोशस्य कोशवाक्यानि आदाय अत्र व्याख्यात्रा प्रदत्तानि। सम्यक्। अग्रे धातुः भवति नीयप्रापणे इति खलु। तस्य तत्सम्बद्धं रूपं मूले दृश्यते। तत्र नीथः नेता, नीधातुः क्थनि नीथ इति जायते। क्थनः कित्वा तु गुणस्तु न भवति सर्वत्रापि, नाम कुश इत्यत्रापि नेता इति अर्थो भवति। यतः कर्तृर्थे एव अयं क्वन् उणादिः। ततः रम् धातुः अग्रे भवति रमुक्रीडायां। ततः क्वन् प्रत्ययः क्थन् प्रत्ययः रम् थ। अत्रापि तदेव नाम अनुदात्तोपदेशो अनुतिनोत्यादीनाम् अनुनासिकलोपचर्येन मकारस्य अनुनासिकभूतस्य लोपः भवति। रथ विभक्तिकार्यकृते रथः इति सिद्ध्यति। व्याख्याता कथयति रथ इति रथाभ्रपुष्पविदुर इत्यमरः। रथः पुमानवयवे स्यन्तने वेतसेऽपि च इति मेदिनीकोशे इत्थं वर्तते इति भावः। सम्यक्। अन्तिमः धातुः दृश्यते काशृदीप्तौ। ततः क्थनि काष्ठमिति सिद्ध्यति। वृश्च इत्यादिना इति सूत्रद्वारा शकारस्य षत्वमपि अत्र अवगन्तव्यम्। अतः काष्ठ नाम क्थनः थ अवशिष्यते। ष्टुत्वद्वारा तत्र काष्ठ विभक्तिकार्यकृते काष्ठम् इति प्रयोगः लभ्यते। ततः अस्मिन् सूत्रे एतावानेव अत्र विशेषः भवति। अग्रिमं सूत्रं पश्यामः। तत्र मूले व्याख्यायाञ्च सूत्रं दृश्यते अवेभ्रियः इति। तत्र अवे इति सप्तमी विभक्तेः एकवचनान्तं भवति। भ्रियः इति पञ्चम्यन्तं भवति। तत्र हनिकुषि इत्यादि सूत्रात् क्थन् इति अनुवर्तते। व्याख्याता कथयति डुभ्रियधारणपोषणयोः अस्मात् अवे उपपदे क्थन् प्रत्ययः स्यात्। अवभृक्थन् क्थनः कित्वात् गुणः न भवति धातोः। अवभृथ विभक्तिकार्यकृते अवभृथः इति सिद्ध्यति। व्याख्याता कथयति दीक्षान्तो अभृथे यज्ञे तत्कर्मार्हं तु यज्ञियम् इत्यमरः। नाम एते पर्यायशब्दाः अवभृत इति शब्दस्य कोशे वर्तन्ते। ततः अस्मिन् सूत्रे अयमेव विशेषः। इदानीम् अग्रिमं सूत्रं वयं पश्यामः। तत्र अग्रे भवति सूत्रं मूले व्याख्यायाञ्च दृश्यते उषि कुषि गर्तिभ्यस्थन् इत्यस्ति। उषि कुषि गर्तिभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं भवति। थन् इति अत्र विधीयमानं प्रथमान्तं भवति। व्याख्याता कथयति उषदाहे कुशनिष्कर्षे गैशब्दे ऋगतौ येषां द्वन्द्वात् पञ्चमी इति। सम्यक्। तत्र गै इति धातुः
सूत्रे ग इति रूपेण दृश्यते खलु। गाश्च इति यद्यपि गा इति अस्ति, गा ऋति, ऋ धातुः ष्टिपा निर्दिष्टः, गा ऋति इति यदा कुर्मः तदा यण् भवति, गर्ति इति जायते। सम्यक् कृतात्वनिर्देशत्वात् अयं धातुः निर्दिष्टः वर्तते। गै इति शब्दार्थकः यः वर्तते, गै शब्दः। अस्तु, तर्हि उषिदाहे, उषदाहे इत्येतस्मात् थनि ओष्ठः इति प्रयोगः साध्यते। उष् थ लघुपदगुणः, यतः इदानीम् अयं थन् कित् गित् ङित्वा नास्ति, अतः ओष् थ ष्टुत्वेन ओष्ठ विभक्तिकार्ये कृते ओष्ठः इति सिद्ध्यति। व्याख्याता कथयति ओष्ठाधरौ तु रदनच्छदौ दशनवाससी इत्यमरः। सम्यक्। कुश निष्कर्षे इति अग्रिमः धातुः उक्तः व्याख्यात्रा। तत्र कोश इति कुश इति धातोः धनि लघुपदगुणे च कोष्ठ इति शब्दः सिद्धः भवति, विभक्तिकार्ये कोष्ठम् इति जायते। पुंसि कोष्ठे अन्तः जठरं कुसूलोऽन्तर्गृहं तथा अमरः, तथा इत्यमरः। कोष्ठं कुक्षिकुसूलयोः इत्यमरः इति तत्र अमरपङ्क्तिः प्रदत्ता। तदनन्तरं अग्रे धातुः गै शब्दे इति उक्तः खलु, गाथा इति भवति। आदे च उपदेशे इति इत्यनेन सूत्रेण आत्वं भवति। थनि परतः गाथ नाम अदन्तलक्षणेटापि गाथा इति सिद्ध्यति। व्याख्याता कथयति गाथा श्लोके संस्कृतान्यभाषायां शेषवृत्तयोः इति मेदनि, भेदनि इति दृश्यते, परन्तु तथा न स्यात्, मेदिनि इत्येव स्यात् इति तत्परिष्करणीयम्। अस्तु, ततः अन्तिमम् उदाहरणं प्रस्तुतम्। अर्थः तत्र ऋगतौ इति धातुः इत्युक्तं खलु। अतः अर्थ इति धातोः थन्, क्षन्तव्यं, ऋ धातोः थन् गुणः अर्थ, अर्थ विभक्तिकार्ये कृते अर्थः इति सिद्ध्यति। व्याख्याता कथयति अर्थरै विभवा अपि इत्यमरः। नाम धनादिषु अर्थेषु इदं प्रयुज्यते, प्रयोजनार्थे अपि अर्थशब्दः प्रयुज्यते। एवम् अमरे विवरणं लभ्यते इति भावः। बाहुलकाच्छोथः इति कथयति। बाहुलकात् प्रकृते शोथः इत्यपि सिद्ध्यति। अत्र शोधातुः स्वीक्रियेत वा अथवा शुगतौ इति अस्ति। शुगतौ इत्यस्मात् धनि गुणे सति शोथः इति सिद्ध्यति। कथयति शोभस्तु श्वयथुः शोथः इत्यमरः। कथयन्नस्ति शुगतौ इत्यस्मात् प्रत्ययः इति। तदेव कश्चन व्रणविशेषः अथवा आघातादिना उत्पन्नं चर्मवार्धक्यं शरीरे यत् कस्मिंश्चित् क्षेत्रविशेषे, शरीरस्य क्षेत्रविशेषे, सः शोभः शोद्धः श्वयथुः इति वा उच्यते इति भावः। एतावान् विशेषः अस्मिन् सूत्रे। अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायां च सूत्रं दृश्यते। सर्ते ऋणित् इत्यस्ति। तत्र सर्तेः इति पञ्चम्यन्तं भवति, णित् इति प्रथमान्तं भवति। उषिकुषि इत्यादिसूत्रात् थन् इति प्रत्ययः अनुवर्तते। व्याख्याता कथयति सृगतौ इत्यस्मात् थन् प्रत्ययः।
सः च णित् भवति इत्यर्थः। अस्मात् थन् इति प्रत्ययः भवति, अपि च तस्य णित्वं भवति। एवं खलु? वा न वा? णित्करणस्य प्रयोजनमस्ति किं? वृद्धिः। तदेव सार्थ इति रूपं सृ थन् स णित्वेन अतिदिष्टः इति कृत्वा अचोन्यणित् इत्यनेन अधुना अजन्तस्य अङ्गस्य वृद्धिः भवति। सार्थ सार्थ इति रूपं सिद्धं भवति। व्याख्याता मूले कथयति सार्थः समूहः, व्याख्याता कथयति सार्थो मणिक्समूहे स्यादपि सङ्घातमात्रके इति मेदिनीकोशे इत्थं लभ्यते इति भावः। सम्यक्। अग्रिमं सूत्रं पश्यामः। तत्र जृवृङ्भ्यामूथन् इत्यस्ति। जृवृङ्भ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं भवति। ऊथन् इति प्रथमान्तं भवति। व्याख्याता कथयति जृवयोहानौ जृषधातुश्च गृह्येते क्व प्रकृतसूत्रे इति भावः। केन? जृ इत्यनेन इति भावः। उर्वरणे आभ्याम् ऊथन् स्यात्। तर्हि जरूथं मांसम् इत्युच्यते। एवं खलु? मांसस्य नामान्तरम् इदं भवति। सम्यक्। तदेव। तर्हि जृधातोः ऊथन्, ऊथनः ऊथ इति अवशिष्यते। जृ ऊथ धातोः गुणः। जर् ऊथ जरूथ नित्करणं तु स्वरविशेषार्थम्। एवं खलु? अतः जरूथ ततः विभक्तिकार्ये कृते जरूथम् इति लभ्यते। सम्यक्। ततः जृषधातुश्च गृह्यते इत्युक्तं खलु? एवं। परन्तु जृष् इति षित् वर्तते, तावानेव भेदः, रूपं तु समानं भवति। व्याख्याता कथयति तस्यार्थमाह मांसमिति। अस्तु। इदानीं वृधातोः ऊथनि वरूथ इति रूपं भवति। प्रकृतेपि तदेव, नाम गुणः भवति धातोः वरूथ इति। मूले कथयति वरूथो रथगुप्तौ न। व्याख्याता कथयति रथगुप्तिर्वरूथो न कुवरस्तु युगन्धरः इत्यमरः। अमरकोशे तथा अर्थद्वयं, नाम रथः इति गुप्तः इति च अर्थः अस्य भवति इति भावः। एवं खलु? अग्रे अस्मिन् सूत्रे एतावानेव विशेषः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति पातृतुदिवचि। मूले पश्यामश्चेत् पातृतुदिवचि रिचि सिचिभ्यः स्थक्, सिचिभ्यः स्थक्। पुनः पठामि पातृतुदिवचि रिचि सिचिभ्यः स्थक् इति। तत्र केषां धातूनाम् अत्र द्वन्द्वः वर्तते, इतरेतरयोगद्वन्द्वः भवति इति व्याख्याता कथयति। पापाने तृप्लवनसन्तरणयोः तुदव्यथने वचि अर्थात् वच परिभाषणे, रिचि अर्थात् रिचिर्विरेचने, सिचि अर्थात् शिचिर्क्षरणे, येषां द्वन्द्वात् पञ्चमी इति कथयति व्याख्याता। एभ्यस्तक् प्रत्ययः स्यात्। थक् कित् अस्ति, थ अवशिष्यते। कित्करणस्य प्रयोजनं तु अनुपदमेव स्फुटीभविष्यति। तत्र पीथ इति प्रथमम् उदाहरणमुच्यते। तर्हि
प्रकृते पापान इति धातोः थक् प्रत्ययः भवति, तस्य थ अवशिष्यते। कित्वात् तत्र गुमास्थागापाजाहाति संहलि इत्यनेन सूत्रेण ईत्वं भवति। तदेव व्याख्याता कथनेन अस्ति, गुमास्थेति त्वम् इति भावः। अतः पीथ पीथ विभक्तिकार्ये कृते पीथः इति शब्दः सिद्धः भवति। रविः सूर्यः इति तस्य अर्थः। द्वितीयः धातुः तृप्लवनसन्तरणयोः इति। तत्र उदाह्रियते तीर्थमिति। तस्य तत्सम्बद्धम् उदाहरणं नैव अस्ति, मूलेपि अस्ति, परन्तु मूले उदाहरणान्तरमपि अस्ति प्रथमधातोः सम्बद्धं। नपुंसकलिङ्गे पीतं घृतं, घृतार्थे अपि पीतशब्दः प्रयुज्यते, परन्तु नपुंसकलिङ्गे दृश्यते मूले। पुल्लिङ्गे चेत् सूर्यार्थे उक्तः वर्तते मूले। अस्तु, अर्थगता चर्चा व्याख्यात्रा अत्र न कृता वर्तते। भवतु नाम तीर्थमिति पश्यामः। तत्र व्याख्याता कथयति ऋत इत्वे, नाम धातुः कः, तृप्लवनसन्तरणयोः, ततः प्रत्ययः थक्। प्रकृते ऋवर्णः यः वर्तते तस्य ऋवर्णस्य ऋत इद्धातोः इत्यनेन सूत्रेण इत्वं विधीयते। एवं खलु रपरसत् तत् प्रवर्तते। ततश्च हलिच इत्यनेन दीर्घः भवति। तीर्थ इति जायते खलु, तदनन्तरं हलिच इत्यनेन दीर्घे सति तीर्थ तीर्थ विभक्तिकार्ये कृते तीर्थ तीर्थम् इति सिद्ध्यति। व्याख्याता कथयति ऋत इत्वेरपरत्वे दीर्घ इति भावः। अङ्गुल्यग्रे तीर्थं दैवं स्वल्पाङ्गुल्योर्मूले कायम् इत्यमरः। एवं हस्तेपि क्षेत्रविशेषस्य तीर्थ इति नाम दृश्यते इति तत्र अमरे उक्तं वर्तते। अग्रे कथयति निपातागमयोस्तीर्थं ऋषिजुष्टे जले गुरौ इत्यमरः। एते निपातः आगमः, तत्र ऋषिजुष्टे जले एतावन्तः अन्यपि अर्थः तीर्थशब्दस्य भवन्ति, गुरुः इत्यपि भवति। अग्रे कथयति व्याख्याता विश्वकोशमाह तीर्थं शास्त्राध्वरेत्यादि। मूले पश्यामः। तीर्थं शास्त्राध्वरक्षेत्रः, ध्वरक्षेत्र उपाय उपाध्याय मन्त्रिषु। शास्त्रम् अध्वरः, क्षेत्रम् उपायः, उपाध्यायः मन्त्री, एतावत्सु अर्थेषु प्रयुज्यते तीर्थशब्दः। अग्रे कथयति अवतार ऋषिजुष्टाम्भः स्त्री रजस्सु च विश्रुतम्। एवं एतेपि अवतारार्थे ऋषिजुष्टार्थे अम्भसः अर्थे स्त्री अपि च रजः, एतेषु अर्थेषु अपि तीर्थ इति शब्दः श्रूयते इति भावः। स्त्रीरजसः अर्थे, न तु स्त्री अथवा रजस् इति यत्र पृथक् अस्ति इति विश्वः। विश्वकोशे इत्थम् उक्तं वर्तते इति भावः। अग्रिमः धातुः तुदव्यथने इति अस्ति सूत्रे। तुदि इका निर्दिष्टः, तत्र उदाह्रियते तुत्थः इति। तुत्थोऽग्निः इति मूले उक्तं खलु। तर्हि तुद् थ चर्त्वात् चर्त्वद्वारा प्राक्तन नाम दकारस्य, तत्र नाम थकारात् पूर्वं विद्यमानस्य दकारस्य तकारः भवति। अतः तुत् थ तुत्थ विभक्तिकार्ये कृते तुत्थः इति सिद्ध्यति।
अग्रे कथयति रञ्जनी श्रीफली तुत्था द्रोणादोला च नलिनी व्याख्याता कथयन्नस्ति एतत् सूक्ष्मोपकुञ्चिका तुत्था कोरङ्गी त्रिपुटा त्रुटिः इत्यमरः अमरकोशे एवं पर्यायशब्दाः दृश्यन्ते। सम्यक्। मूले तु अग्निः इत्येव उक्तम्। वचि अर्थात् वचपरिभाषणे इति अस्ति अग्रिमः धातुः सूत्रे। उक्थं सामभेदः इत्युच्यते। सामभेदविशेषः वच धातोः थक् इति प्रत्ययः सर्वत्रापि थक् इत्येव एवं खलु। ततः वज्रवीयजादिनाङ् इत्यनेन धातोः सम्प्रसारणं भवति उच् थ चोः कुः इत्यनेन चकारस्य कुत्वेन उक्थ विभक्तिकार्ये कृते उक्थः इति प्रयोगः सिद्धः भवति। ऋचिर्विरेचने इति अग्रिमः धातुः भवति ऋच्। सूत्रे इकानिर्दिष्टः वर्तते। ऋच् धातोः थक् भवति। कित्वात् लघुः पदगुणः न भवति। कुत्वात् चकारस्य नाम चोः इत्यनेन चकारस्य ककारे सति रिक्थ इति लभ्यते। व्याख्याता कथयति द्रव्यं वित्तं स्वापतेयं ऋक्थं धनं वसु इत्यमरः। धनस्य पर्यायशब्देषु अयं ऋक्थ इति शब्दोऽपि भवति इति भावः। ततः शिचिरक्षरणे इति धातुः सिचि एवम् इकानिर्दिष्टः वर्तते। शोपदेशः सिच् थ सिक्थ एवं खलु। परन्तु ततः पूर्वं मूले किमुक्तमस्ति बाहुलकादृचेरपि एवं खलु। रिक्थम् इति अस्माभिः ऋच् धातोः साधितं खलु। एवमेव एकः धातुः वर्तते ऋच् ऋदुपदः तस्मादपि भवति। अतः ऋक्थम् इत्यपि भवति। अतः कथयति मूले रिक्थं ऋक्थं धनं वसु इति। अधुना सिक्थं प्रति आगच्छामः। तर्हि शिचिरक्षरणे इति धातुः शोपदेशः इरित् तस्य तत्र सिच् इति अवशिष्यते। थकि सिच् थ पुनः कुत्वद्वारा सिक् थ इति जायते। विभक्तिकार्ये कृते सिक्थम् इति लभ्यते। तत्र व्याख्याता कथयति अर्थविवरणं करोति कोशपङ्क्तिं पुरस्कृत्य सिक्थो भक्तपुलाकेन मधुच्छिष्टे नपुंसकम् इति मेदिनि। अग्रे मधुक्षौद्रं मक्षिकादिमधुच्छिष्टं तु सिक्थकम् इत्यमरः इति कथयति। एते अर्थाः कोशात् अत्र गृहीतुं शक्याः पर्यायशब्दान् ज्ञात्वा। अस्तु, एतावानेव विशेषः अस्मिन् सूत्रे अस्ति। अग्रिमं सूत्रं पठामः। मूले व्याख्यायाञ्च अग्रे सूत्रं दृश्यते अर्तेर्निरि इति। तत्र अर्तेः इति पञ्चम्यन्तं भवति। निरि इति सप्तम्यन्तं सप्तमी विभक्तेः एकवचनान्तं भवति। पातृतुदिवचि इत्यादि सूत्रात् प्रकृते थक् इति अनुवर्तते। व्याख्याता कथयति ऋगतौ अस्मात् थक् इति शेषः निर्वृथं साम उपसर्गे सति निरुपपदत्वात् ऋधातोः थक् कित्वात् गुणादिकं न भवति। निर्ऋथ विभक्तिकार्ये कृते निर्ऋथ नाम साम्नः नाम विशेषः भवति। अयं मूलेपि निर्ऋथं साम इत्येव उदाहृतम्।
अग्रिमं सूत्रं पठामः। मूले व्याख्यायां च सूत्रं दृश्यते। निशीथगोपीथावगताः इति। निशीथश्च गोपीथश्च अवगतश्च एतेषां त्रयाणाम् इतरेतरयोगद्वन्द्वः वर्तते। प्रथमाविभक्तेः बहुवचनान्तं भवति। अत्र पदम् एकमेव पदमस्मिन् सूत्रे वर्तते। तत्र व्याख्याता कथयति शीं स्वप्ने निपूर्वः क्व निशीथ इत्यत्र, पापाने गोपूर्वः क्व गोपीथ इत्यत्र, गाङ्गतौ पूर्वकः क्व अवगत इत्यत्र। एतेभ्यः थक् स्यात्। थक् प्रत्ययः निपात्यते वस्तुतः अत्र। निशीथ कथयति कित्वान्न गुणः नि उपसर्गपूर्वकात् शी धातोः थकि निशीथ इति भवति। कः अर्थः इति चेत् तदेव नाम रात्रेः अर्धभागविशेषाय उच्यते। कथयन्नस्ति अर्धरात्रनिशीथौ द्वौ यामप्रहरौ समौ इत्यमरः। नाम रात्रेः अर्धभागः निशीथ इत्युच्यते। अग्रे कथयति निशीथस्तु पुमानर्धरात्रे स्याद्रात्रिमात्रके इति मेदिनी। सम्यक्। ततः तत्र उक्तं खलु नाम पापाने गोपूर्वः धातुः यः तस्मात् थक् गोपीथ इति शब्दः निपातितः अस्ति। व्याख्यातः गोपीथः सोमपानम् अत्र थकि परतः तद् घुमास्थकापाजाहाति सांघल इत्यनेन ईत्वम् अपि अवगन्तव्यं। गो पा थ गोपीथ गोपीथ सोमपानार्थे इदं प्रयुज्यते। तीर्थमिति तु वृत्तिः, वृत्तौ तु तीर्थमिति उक्तं वर्तते। गुहास्थेतीत्वम् अस्तु। इदानीम् अवपूर्वकात् तत्र गाङ्गतौ इति धातोः थक् व्याख्यातः थकि धातोः आकारस्य ह्रस्वत्वं निपात्यते सूत्रे। अतः अवगत विभक्तिकार्ये कृते अवगतः कोऽर्थः प्रातस्मातः इत्यस्ति। एवं किल नाम प्रातः काले स्नानं कृतवान् भवति सः अवगतः इति भाति। अथवा करोति सः अवगतः स्नानं प्रातःकाले यः करोति। अस्तु, अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायां च सूत्रं दृश्यते। गश्चोदि इत्यस्ति। तत्र गः इति पञ्चम्यन्तं भवति। पञ्चमीविभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। उदि इति सप्तम्यन्तं सप्तमीविभक्तेः एकवचनान्तं भवति। सम्यक्। पातृतुदि इत्यादि सूत्रात् प्रकृते थक् इति लभ्यते इति अनुवर्तते। व्याख्याता कथयति गै शब्दे इत्यस्य कृतात्वानुकरणस्य ग इति षष्ठ्यन्तं क्व सूत्र। आतो धातुः इति आकारलोपः। उदि उपपदे गै धातोः थक् प्रत्ययः स्यात्। तर्हि षष्ठ्यन्तस्वीकारापेक्षया पञ्चम्यन्तमेव स्वीकर्तुं शक्यते खलु। गै धातोः थक् स्यात् इति खलु उच्यमानं वर्तते। षष्ठ्यन्तं स्वीकृत्य पुनः पञ्चम्यर्थे षष्ठी इति व्याख्याने तु गौरवं खलु स्यात्। एवं किल। अग्रे कथयति धृतिसीमन्तरहितो रोमन्थोद्गीतबुदुदाः इत्यमरः। अमरकोशे इत्थं वर्तते इति भावः। एते अर्थाः भवन्ति अस्य शब्दस्य कस्य साधनीं किमस्ति उद्गीत इति साधनं। उद् गा थ थकि तदेव
गुमास्तागापजाहति सांघालि इत्यनेन ईतम् उद्गीथ धृतिसीमन्तरहितो रोमन्थोद्गीतबुदुबुदाः इत्यमरः। परन्तु मूले उक्तम् उद्गीथः साम्नो भागविशेषः इति। परन्तु अस्य ओम् इत्येतस्यापि पर्यायान्तरं भवति खलु एतत् उद्गीथ इति शब्दः इति स्मर्यते मया। अत्र तु तादृशी चर्चा नास्ति। भवतु। अग्रिमं सूत्रं पठामः। समीणः इत्यस्ति सूत्रे। समी इति प्रथमं पदं सप्तम्यन्तम्, इणः इति पञ्चम्यन्तं भवति। पातृतुदि इत्यादि सूत्रात् थक् इति अनुवर्तते। व्याख्याता कथयति समी उपपदे इणधातोः थक् इत्यर्थः। समिथः समिथः विभक्तिकार्ये कृते समिथः इति। मूले कथयति समिथो वह्निः सङ्ग्रामश्च। व्याख्याता कथयति वेदभाष्ये त्वस्य सङ्ग्रामपरत्वम् उक्तं। कस्यचित् रचितस्य वेदभाष्ये सङ्ग्राम इति अर्थः उच्यते, परन्तु दीक्षितेन मूले वह्निः इत्यपि अर्थः उच्यमानः अस्ति। सम्यक्। अग्रे मूले व्याख्यायां च सूत्रं दृश्यते। तिथपृष्ठगूथयूथप्रोथाः इति। प्रकृते तिथश्च पृष्ठश्च गूथश्च यूथश्च प्रोथश्च एवं खलु। तिथपृष्ठगूथयूथप्रोथाः इति इतरेतरयोगद्वन्द्वः दृश्यते। प्रथमविभक्ते बहुवचनान्तम् इदं भवति। थक् प्रत्ययान्ताः इति शब्दाः निपात्यमानाः सन्ति। के अत्र धातवः सन्ति व्याख्याता कथयति। तिजनिशाने पृषुसेचने गु पुरीषोत्सर्गे यु मिश्रणे पृङ्गतौ एते थक् प्रत्ययान्ताः निपात्यन्ते इत्यर्थः। सम्यक्। तर्हि पञ्चभ्यः धातुभ्यः थक् प्रत्ययान्ताः शब्दाः एते निपात्यन्ते। व्याख्याता कथयति तिजनिशाने इत्यस्मात् थकीयाः तिजेर्जलोपश्च निपात्यते इति भावः। मूले उक्तं खलु तिजेर्जलोपः। सम्यक्। तस्यार्थमाह कामः इति मूले उक्तं खलु। तत्र तिथः अनलः कामश्च एवं खलु। अनलोपि भवति कामः इति अर्थद्वयं भवति इति। अग्रे पृषसेचने इत्यस्मात् थकी पृष्ठ इति निपात्यते खलु। तत्र मूले उक्तं पृष्ठं। व्याख्याता कथयति पृष्ठमिति पृष्ठं तु चरमं तनोः इत्यमरः। नाम चरमः पृष्ठे विद्यमानः भागविशेषः। चरमः वस्तुतः अन्तिममिति भवति। अन्तिमभागविशेषः तनोः पृष्ठम् इत्युच्यते। अग्रेपि कथयति पृष्ठं चरममात्रेपि देहस्य अवयवान्तरे इति मेदिनी। सम्यक्। तत्र पृषधातोः थ भवति, थक् भवति, अपि च ष्टुत्वात् थकारस्य ठकारः लभ्यते। पृष्ठ इति सिद्ध्यति। ततः गु पुरीषोत्सर्गे इत्यस्ति खलु। गूथं मूले उक्तं गूथं विष्ठा इति। मलं मलाय अपि उच्यते। धातोर्दीर्घत्वं च निपात्यते। गुपुरीषोत्सर्गे इत्येव अस्ति खलु। अतः थकि दीर्घत्वमपि भवति। थकः कित्वात् गुणस्तु न भवति। व्याख्याता विष्ठेति पुरीषगूथे वर्चस्कम् अस्त्री विष्ठाविषौ स्त्रियाम् इत्यमरः। सम्यक्। ततः युमिश्रणे इति धातुः अस्ति खलु अग्रिमः। व्याख्यात्रयः उक्तः। ततः
थकि यूथ इति जायते। यूथं समूहः, वानरयूथमुख्यम् इत्यादयः श्लोकाः श्रूयन्ते खलु। कथं अत्रापि निपातनात् दीर्घः यूथ, दीर्घसति यूथ इति जायते। समूहः इति व्याख्याते सजातीयैः कुलं यूथं तिरश्चां पुन्नपुंसकम् इत्यमरः। प्रोथ इति शब्दः अन्तिमः अस्ति खलु, तत्र पृङ् धातु, तस्मात् थकि पृधातोः रूपं व्याख्यातः ननु थकः कित्वेन कथं गुणित्यताः निपातनात् इति मूले उक्तं खलु। मूले निपातनचर्चा कृता वा पश्यामः। प्रोथमस्त्री तुरुङ्गास्य प्रोथः प्रस्थित उच्यते, तावदेव निपातनात् इति किमपि नोक्तं। तदेव कथयन्नपि अस्ति अग्रे, क्वचिदिदं वाक्यं मूलपुस्तकेषु नोपलभ्यते इति। अस्तु, अग्रे किं कथयति, गतयो मूः पञ्चधाराः घोणातु प्रोथम् अस्त्रियाम् इत्यमरः इति अश्वस्य मुखविशेषार्थे। अपि च अन्ये च पर्यायशब्दाः उक्ताः एव। अग्रे कथयति प्रोथो अस्त्री हयघोणायां घोणा नाम मुखविशेषः, मुखम् इति। अतः हयः नाम अश्वः, तस्मिन् अर्थे अपि प्रयुज्यते इति मेदिनी इति मेदिनीकोशे इत्थम् उक्तं वर्तते इति भावः। इति तिथपृष्ठगूथयुथप्रोथाः इति सूत्रगतः विशेषः भवति। इदानीं वयम् अग्रिमं सूत्रं पठिष्यामः। सुदीर्घं सूत्रं भवति अग्रे। अत्र केचन धातवः पठिताः वर्तन्ते, तेभ्यः रक् प्रत्ययः उच्यमानः वर्तते। सूत्रमादौ वयं पठिष्यामः। आम्, तत्र सूत्रं भवति स्फायि तञ्चि वञ्चि शकि क्षिपि क्षुदि सृपि तृपि धृपि वन्द्युन्दि श्विति वृत्यजिनी पदि मदि मुदि खिदि छिदि भिदि मंदि चंदि दहि दसि दंभि वसि वाशि शीं हसि सिधि शुभिभ्यो रक्। स्फायित इत्यतः आरभ्य शुभिभ्यः एतावत्पर्यन्तं तत्र पञ्चम्यन्तं पदं भवति। पञ्चमी विभक्तेः बहुवचनान्तं रक् इति विधिमानं प्रथमान्तं। स्फायि इत्यनेन स्फायि वृद्धौ इति धातुः ग्राह्यः इति व्याख्यातारं पश्यन्तु, क्रमशः कथयन्नस्ति, परिचाययन्नस्ति धातून् अर्थसहितान्। ततः तञ्चि इत्यनेन तञ्चुसङ्कोचने, वञ्चि इत्यनेन वञ्चुप्रलम्भने, शकि इत्यनेन शक्लुशक्तौ, ततः क्षिपि इत्यनेन क्षिपप्रेरणे, ततः क्षुदि इत्यनेन क्षुदिरसम्पेषणे, सृपि इत्यनेन सिप्लुगतौ, तृपि इत्यनेन त्रिपप्रीणने, दृपि इत्यनेन हर्षमोचनयोः दृपहर्षमोचनयोः, वन्दि इत्यनेन दृपि वन्दि अस्ति खलु अग्रे, वदि अभिवादनस्तुत्योः, उन्दि इत्यनेन उन्दीक्लेदने, श्विति इत्यनेन श्वितावरणे, वृति इत्यनेन वृतुवर्तने, अजि इत्यनेन गतिक्षेपणयोः, नि इत्यनेन णीयप्रापणे, पदि इत्यनेन पदगतौ, मदि इत्यनेन मदिहर्षे, मुदि इत्यनेन मुदहर्षे, खिदि इत्यनेन खिददैन्ये, छिदि इत्यनेन छिदिर्द्वैधीकरणे, भिदि इत्यनेन भिदिर्विदारणे, मन्दि इत्यनेन मदिस्तुतौ,
चन्दी इत्यनेन चदि आह्लादने, दहि इत्यनेन दहभस्मीकरणे, दसु दसि इत्यस्ति खलु, दसि इत्यनेन दसु उपक्षये, दम्भि इत्यनेन दम्भने, वसि इत्यनेन वसनिवासे, वाशि इत्यनेन वाश्शब्दे, शीङ् इत्यनेन शीङ् स्वप्ने, हसि इत्यनेन हसे हसने, ततः सिधि इत्यनेन शिधगत्यां, शुभि इत्यनेन शुभदीप्तौ। एते धातवः ग्राह्याः अग्रे गच्छति। येषां द्वन्द्वात् पञ्चमी, प्रायः 32 एते धातवः सन्ति इति अहं चिन्तयामि। मया तथा गणितं, गणनायाम् इतस्ततः भेदः भवितुम् अर्हति, द्रष्टव्यम्। अस्तु, येषां द्वन्द्वात् पञ्चमी, एभ्यः धातुभ्यः रक् प्रत्ययः स्यात्। सम्यक्। तर्हि मूले एव उक्तमस्ति खलु, 32 रक् स्यात्, नाम 32 एभ्यः धातुभ्यः रक् इति प्रत्ययो भवति इति भावः। सम्यक्। इदानीम् एकमेकं रूपं वयं साधयामः। सर्वादौ तत्र रूपं साधनीयमस्ति स्फारम्। कः धातुः अत्र उक्तः? स्फायि वृद्धौ इति। तर्हि स्फाय ईदित् अस्ति, सः स्फाय इति अवशिष्यते। स्फाय रक्, स्फाय र। व्याख्याता कथयति यकारलोपमाः वलीयलोपः। तर्हि स्फाय र इत्यवस्थायां लोपव्यर्वलि इत्यनेन यकारस्य लोपे सति स्फार, स्फारा विभक्तिकार्ये कृते स्फारम् इति सिद्ध्यति। पुनः पुनः वर्धते यत्। व्याख्याता कथयति नेडवशीकृति इति निषेधात् इडागमो न भवति। सम्यक्। स्फारं भूयश्च भूरि च इत्यमरः। स्फारः स्यात् पुंसि विकटे करकादेश्च बुद्बुदे इति मेदिनी। सम्यक्। अग्रे व्याख्याता तञ्चुधातोः रक् प्रत्यये कुत्वविधिं स्मारयति इति कथयति। अस्तु, लक्ष्यं किमस्ति? तक्रम् इति। तक्र इति शब्दः संसाध्यः। तर्हि तञ्च् रक् इति भवति। प्रकृते तदेव, नाम आदौ प्रकृते स्फायि तञ्च् इत्यादि सूत्रद्वारा रक् प्रत्ययः भवति। तञ्च् रक्, ततः अनिधतां हलोपतः याङ्गित् इत्यनेन अनुनासिकलोपः भवति। तच् र, ततः ण्यङ्क्वादित्वात् कुत्वं, ण्यङ्क्वादिषु च इति सूत्रं पूर्वं पठितं खलु, तेन कुत्वं भवति। चकारस्य ककारः तक्र तक्रा, तक्रमिति अग्रे गच्छति। तक्रं हि उदश्वित् मथितम् इत्यमरः। उदश्वितः नामान्तरं भवति तक्रं, नाम मन्थनानन्तरं यत् तरलद्रव्यं लभ्यते, भोजनादौ पीयते, अन्नेन सह मिश्रीकृत्य सेव्यते च, अन्नादिभिः मिश्रीकृत्य। तञ्चि अग्रे वञ्चि इति धातुः भवति। तञ्चु धातुस्तु सङ्कोचनार्थकः, वञ्चु प्रलम्भने इति धातोः वक्रमिति रूपं साध्यते। तद् व्याख्याता कथयति वञ्चि धातोः रूपं कित्वान्न लोपः, तदेव अनिधतां हलोपतः। एतद् गत उदाहरणे अपि अवगन्तव्यं, तत् अत एव स्मारितमस्माभिः। तर्हि वचि रक् स्फायितञ्चि इत्यादि सूत्रेण रक् भवति। अत्रापि कथयति ण्यङ्क्वादित्वात् कुत्वं। तर्हि वक् र वक्रा,
विभक्तिकार्ये कृते वक्रम् इत्युक्तमस्ति मूले। व्याख्याता कथयति आविद्धं कुटिलं भुग्रं वेल्लितं वक्रमित्यपि अमरः इति। सम्यक्। अग्रे धातुः भवति शकी, सूत्रे दृश्यते। शक्ल इति धातुः तत्र शक्त्यर्थकः भवति। शकधातोः रक् शक्र इति जायते। तदेव व्याख्याता कथयति शक्लधातोः रूपं कथयति जिष्णुर्लेखर्षभः शक्रः इति। जयोऽथ कुटजः शक्रः इति चामरः शक्रः पुमानदेवराजे कुटजार्जुनभूरुहोः इति मेदिनी। देवराजेन्द्रादिषु अर्थेषु अथ इन्द्रदेवराजादिषु अर्थेषु अयं शब्दः प्रयुज्यते। सम्यक्। ततः क्षिपप्रेरणे क्षिपि इति अस्ति खलु मूले, तस्मात् प्रयोगः साध्यते। क्षिप्रं व्याख्याता कथयति सः तु कोशस्य उदाहरणं ददाति। क्षिपधातोः स्फायितञ्चित्यादिसूत्रेण रकिसति क्षिप्रा विभक्तिकार्ये कृते क्षिप्रम् इति सिद्ध्यति। व्याख्याता कथयति क्षिप्रक्षुद्राभीप्सित पृथुपीवर बहुप्रकर्षार्था इत्यमरः इति अमरकोशे उक्तं वर्तते इति भावः। शीघ्रादिषु अर्थेषु इदं प्रयुज्यते। सम्यक्। अग्रे क्षुदि इति अस्ति खलु मूले, अर्थात् क्षुदिरसम्पेषणे इति धातुः भवति। स्फायितञ्चित्यादिना रक् क्षुद्र इति मूले क्षुद्रः इति उदाहृतं। व्याख्याता कथयति कदर्थे कृपणक्षुद्र किं पचानं मितं पचाः इत्यमरः। क्षुद्रः स्यात् अधमक्रूरकृपाणाल्पेषु इति मेदिनी इत्यादि स्पष्टम्। अन्यानि उदाहरणानि स्फुटानि एव सन्ति, अतः तत्र सारल्यमेव अस्ति। मूलं पठित्वा स्फुटता भवति, अतः अग्रिमं विवरणं मया न क्रियते इति व्याख्यात्रा कथयति। अस्तु, वयम् एकमेकं धातुमादाय सर्वाणि रूपाणि पश्यामः। अग्रे सृपि इति उक्तं खलु मूले। कः धातुः? सृप्लुगतौ इति। तस्मात् रकः कित्वाद लघुपदगुणः न भवति, अतः सृप्र इति जायते। सृप्रश्चन्द्रः। सम्यक् इति सिद्ध्यति। ततः अग्रिमः धातुः भवति तृपि इति। तृपप्रीणने इति खलु धातुः। रकि सति तृप्र इति भवति। विभक्तिकार्ये कृते तृप्रः इति जायते। तृप्रः पुरोडाशः, यागादिषु पुरोडाशः प्रयुज्यते खलु, तृप्रः इति शब्दः तदर्थं प्रयुज्यते। अग्रे दृप हर्षमोचनयोः इत्यस्मात् रकि दृप्र इति शब्दः सिद्धः भवति। मूले उक्तं दृप्रो बलवान् इति। सम्यक्। ततः अग्रे वदि इति धातुः उक्तः खलु मूले, अर्थात् वदि अभिवादनस्तुत्योः इति भवति। वन्द्रः इति त्वान्नुं भवति। नलोपः तु न भवति अनिदिताम् इत्युक्तेः इति निषेधोक्तेः। अस्तु, तर्हि वन्द्रः सम्यक्। पूजकः इति भवति। सम्यक्। ततः उन्दी इति धातुः अग्रे भवति। तस्य उदाहरणं तत्सम्बद्ध उदाहरणचर्चां वयम् अग्रिमे पाठे करिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभृविजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्माकं क्रमे उणादिप्रकरणस्य
द्वितीयस्य पादस्य अयं प्रथमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।